राष्ट्रीय हिंदी विश्वविद्यालय स्वागतम वर्तते। इस शास्त्रार्थ सभा में विविध क्षेत्रों के विविध प्रदेशों से समागत विद्वानों का हम स्वागत करते हैं। आप सभी से हम आग्रह करते हैं कि आप सभी अपना अपना स्थान ग्रहण करें। इस शास्त्रार्थ सभा में भारतीय दर्शने युगानुकूल पुरुषार्थ मीमांसा इस विषय पर शास्त्रार्थ आयोजित है। हमारे विश्वविद्यालय के माननीय कुलपति जी प्रोफेसर रजनीश कुमार शुक्ल जी और इस शास्त्रार्थ सभा की अध्यक्षता करने के लिए हम लोगों के बीच में उपस्थित प्रोफेसर यज्ञेश्वर शास्त्री जी, प्रोफेसर मधुसूदन पेन्ना जी कुलपति, कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालय रामटेक, प्रोफेसर श्रीनिवास शास्त्री जी कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालय रामटेक से, और प्रोफेसर सच्चिदानंद मिश्र सदस्य सचिव ICPR, प्रोफेसर गणेश ईश्वर भट्ट जी केंद्रीय संस्कृत विश्वविद्यालय श्रृंगेरी पीठ से, श्रृंगेरी परिसर से आप हमारे बीच में उपस्थित हैं। प्रोफेसर अंबिका दत्त शर्मा जी, प्रोफेसर SR भट्ट जी, डॉक्टर धनंजय राव जी, श्री सचिन द्विवेदी जी और प्रोफेसर कृष्णचंद पांडे जी मंच पर विराजमान हैं। अब हम इस कार्यक्रम की विधिवत शुरुआत के लिए सर्वप्रथम जो हमारी परंपरा है कि निर्विघ्नता की सिद्धि के लिए हम लोगों के बीच में आंध्र विश्वविद्यालय से आई हुई शोधार्थी श्रीमती द्राक्षायणी मंडुआ जी, आप दर्शन विभाग में शोधार्थी हैं, हम आपसे आग्रह करते हैं मंगलाचरण के लिए। सभा सरस्वत्यै नमः। श्री गुरुभ्यो नमः। अत्र उपस्थिता सर्वेभ्यः मम सादर प्रणामान् व्याहरामि। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन् नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। हरिः ॐ। शान्ति शान्ति शान्तिः। न कर्मणा फ्रॉम महानारायणोपनिषद। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकन्निहितं गुहायां विभ्राजते तद्यतयो विशन्ति। वेदान्त विज्ञान सुनिश्चितार्था संन्यास योगाद्यतयः शुद्ध सत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे। दह्रं विपापं परमेश्मभूतं यत्पुण्डरीकं पुरमध्यसद्गस्थं तत्रापि दह्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं। यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। ओम शांति शांति शांतिः। ऐकमत्य सूक्तम्। ओम सं समिद्युवसे वृषन्नग्ने विश्वा आन्यर्य आ
इळस्पदे समिध्यसे स नो वसून्याभरा संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवा भागं यथा पूर्वे संज्ञानाना उपासते समानो मन्त्रः समितिः समानी समानं मनस्सः चित्तमेषाम् समानं मन्त्रमभिमन्त्रये वः समानेन वो हविषा जुहोमि समानीव आकूतिः समाना हृदयानि वः समानवस्तुवो मनो यथा वस्तु सहासति ओम शांति शांति शांति। नेक्स्ट नारायण उपनिषद। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। अध पुरुषो ह वै नारायणो कामयत प्रजा सृजेति नारायणात् ब्रह्मा जायते नारायणाद् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते। ओम अध नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति विन्दते प्राजापत्यगुं रायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकधा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। ओम नमो नारायणायेति मंत्रोपासकः वैकुंठ भुवन लोकं गमिष्यति तदिदं परं पुंडरीकं विज्ञानघनं तस्मात् तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकन्नारायणं कारणरूपमकार परब्रह्मो। ओम एतदधर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापन्नाशयति। ओम शांति शांति शांति। धन्यवादः। मंगल मूर्तये नमः। धन्यवादाः। अब समागत अतिथियों का, विद्वानों का सत्कार हो। इस परंपरा के क्रम में अब हम अपने विश्वविद्यालय के यशस्वी कुलपति प्रोफेसर रजनीश कुमार शुक्ल गुरुजी से आग्रह करेंगे
आग्रह करते हैं कि आप समुपस्थित आवाहित विद्वानों का सूतमाला और अंग वस्त्रम से पुस्तक देकर इनको सम्मानित करें, क्योंकि अपनी परंपरा है कि अतिथि देवो भव और आगता नाम आवाहिता नाम अतिथि नाम विदुषाम अत्र स्वागतम व्याहरामो वयम करतल ध्वनिना भवन्तः अपि तावत् स्वागते सन्नद्धाः भवन्तु संलग्नाः भवन्तु इति। माननीय कुलपति जी इस शास्त्रार्थ सभा के अध्यक्ष प्रोफेसर यज्ञेश्वर शास्त्री जी का सम्मान कर रहे हैं। महोदय, आपका बहुत बहुत स्वागत है महात्मा गांधी अंतर्राष्ट्रीय हिंदी विश्वविद्यालय में। और यह जो शास्त्रार्थ सभा आयोजित हो रही है, यह केंद्रीय संस्कृत विश्वविद्यालय नवदिल्ली और महात्मा गांधी अंतर्राष्ट्रीय हिंदी विश्वविद्यालय के संयुक्त तत्वावधान में, अब हमारे माननीय कुलपति जी भारतीय दार्शनिक अनुसंधान परिषद के पूर्व अध्यक्ष प्रोफेसर एस.आर. भट्ट महोदय का स्वागत कर रहे हैं। महोदय का हार्दिक स्वागत है, अभिनंदन है, वंदन है। नसा सभा यत्र न संति वृद्धा, वह सभा नहीं। तो ज्ञान वृद्धा अत्र समुपस्थिता सन्ति। दर्शन शास्त्र के प्रकांड पंडित सागर विश्वविद्यालय से चल करके आए हुए हैं प्रोफेसर अंबिका दत्त शर्मा जी का हमारे विश्वविद्यालय के यशस्वी कुलपति जी सम्मान कर रहे हैं। महोदय, आपका बहुत बहुत स्वागत है, अभिनंदन है, अभिनंदनानि, स्वागतम स्वागतम शुभ स्वागतम मान्यः। स्वागत क्रमे भारतीय दार्शनिक अनुसंधान परिषद सदस्य सचिव प्रोफेसर सच्चिदानंद मिश्र महाभागा नाम स्वागतम, शुभ स्वागतम मान्यः, शुभ स्वागतम भवताम। स्वागत के क्रम में डॉक्टर धनंजय राव जी का स्वागत माननीय कुलपति जी द्वारा आप पूर्ण प्रमति संस्था बेंगलुरु से इस सब शास्त्रार्थ सभा में आए हुए हैं। महोदय, आपका बहुत बहुत स्वागत है, अभिनंदन है, वंदन है। अब हम लोगों के बीच में श्रीलंका से आए हुए डॉक्टर अमृतानंद जी, अमृतानंद महोदया नाम अपि स्वागतम शुभ स्वागतम भवताम शास्त्रार्थ सभायां बौद्ध दर्शने ते निष्णाताः अमृतानंद स्वामीवर्याः बौद्ध दर्शने ते निष्णाताः तेषाम् अत्र बहुशः स्वागतम शुभ स्वागतम मान्यः। स्वागत क्रमे कवि कुल गुरु कालिदास संस्कृत विश्वविद्यालय के माननीय कुलपति प्रोफेसर मधुसूदन पेन्ना सर का महात्मा गांधी अंतर्राष्ट्रीय हिंदी विश्वविद्यालय के यशस्वी कुलपति जी के द्वारा स्वागत और अभिनंदन है। महोदय, बहुत बहुत स्वागत है, बहुत बहुत अभिनंदन है। प्रोफेसर गणेश ईश्वर भट्ट जी, आप केंद्रीय संस्कृत विश्वविद्यालय नवदिल्ली के श्रृंगेरी परिसर में आचार्य हैं, आप वेदांत दर्शन के आचार्य हैं। महोदय, आपका बहुत बहुत स्वागत है, अभिनंदन है। हमारे माननीय कुलपति जी आपका स्वागत कर रहे हैं। हम सभी धन्य हैं आप जैसे विद्वानों को प्राप्त करके। हम लोगों के बीच में डॉक्टर श्रीनिवास शास्त्री जी हैं, आप भी कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालय से हैं। माननीय का भी स्वागत है, अभिनंदन है। स्वागत क्रम में हम लोगों के बीच में श्री सचिन द्विवेदी जी हैं। श्री सचिन द्विवेदी जी का भी हार्दिक स्वागत है, अभिनंदन है। माननीय कुलपति जी आपका भी स्वागत कर रहे हैं। हम सभी करतल ध्वनि से आपका स्वागत करते हैं, अभिनंदन करते हैं। तो अब स्वागत के उपरांत हम लोगों के बीच में एक और शुभ सूचना आई हुई है। हम लोगों के बीच में काशी की परंपरा के निष्णात विद्वान न्याय शास्त्र के प्रोफेसर सच्चिदानंद मिश्र सर, आप सदस्य सचिव हैं
ICPR के, आपकी एक पुस्तक है नवचारवाक कारिकावली अभिनव बारहस्पत्य दर्शनम, इसका विमोचन होना है। तो अब यह इससे सुंदर अवसर क्या हो सकता है जहां विदुषाम समवायः, तो विदुषाम समवाये पुस्तकस्य विमोचनम इदानीम, और पुस्तक के विमोचन के लिए हमारे विद्वान लोग, अतिथि लोग और इस विश्वविद्यालय के यशस्वी कुलपति जी इस पुस्तक का विमोचन कर रहे हैं। नवचारवाक कारिकावली अभिनव बारहस्पत्य दर्शनम, प्रोफेसर सच्चिदानंद मिश्र जी की यह अभिनव कृति है। आप सभी से आग्रह है कि करतल ध्वनि से इस पुस्तक के विमोचन में आप सभी आदरणीय बहुत बहुत अभिनंदन इस नवकृति के लिए। और हम सभी गौरवान्वित हैं कि यह क्षण आपने महात्मा गांधी अंतर्राष्ट्रीय हिंदी विश्वविद्यालय को दिया। ये तदर्थ हम आप सभी आपके प्रति आभारी हैं। अब हम लोग पहले से कुछ विलंबित हैं और यह जो विषय है, उम्मीद नहीं थी कि इतनी भीड़ होगी। हम लोगों को फिर से स्थान परिवर्तित करना पड़ा, तो कुछ विलंब जरूर हुआ है, लेकिन कहा गया है कि देर का फल जो है बड़ा सुखदायी होता है। विलंब जरूर हुआ है, लेकिन अब हम सभी जिस क्षण के लिए लालायित हैं वह क्षण आ चुका है, जो कि विषय आप लोगों के सामने है, भारतीय दर्शनेषु युगानुकूल पुरुषार्थ मीमांसा। इस विषय पर भारतवर्ष के विभिन्न हिस्सों से आए हुए अपने अपने विषय के निष्णात पंडितों के मध्य में इस विषय पर गंभीर चर्चा होगी, और जो अपने भारत की शास्त्रार्थ की पुरातन परंपरा रही है उसका भी एक विराट दर्शन होगा। यह नहीं समझना है कि केवल 8 ही लोग, 10 लोग इस मंच पर हैं। समझिए कि संपूर्ण भारतवर्ष यहाँ पर उपस्थित है, और उस अतीत को आप याद करके, और उस अतीत को जब आपने सुना होगा या शास्त्रार्थ परंपरा को प्रत्यक्ष शास्त्रार्थ होते देखा होगा, वही सुख आपको प्राप्त होने वाला है। अब मैं सीधे इस कार्यक्रम के अध्यक्ष प्रोफेसर यज्ञेश्वर शास्त्री सर गुरुजी को सादर हम आमंत्रित करते हैं, और आप इस परंपरा को आगे बढ़ाएं। प्रोफेसर यज्ञेश्वर शास्त्री। पुस्तक जपवटहस्ते वरदाभय चिन्हचारु बाहुलते कर्पूरामलदेहे वागीश्वरी चोदयाश मम चेतः वागीश्वरी चोदयाश मम वाचम्। मान्याः विद्वत्तलजाः अन्ये विद्वांसः सहृदयाश्च, अद्य अस्य शास्त्रार्थसभायाः विषयोऽस्ति भारतीय दर्शने युगानुकूल पुरुषार्थ मीमांसा। किंचित् प्रास्ताविकं प्रस्तूयते पूर्वं, यतो हि शास्त्रार्थ सभा संस्कृतभाषायामेव चलति, न तो आङ्ग्लभाषायां वा हिन्दीभाषायां। परन्तु अद्य हिन्दीभाषायामपि विद्वांसः वदन्ति, संस्कृतभाषायामपि वदन्ति, आङ्ग्लभाषायामपि वदन्ति। ह्यः किल रात्रौ अस्य सभायाः अध्यक्षाः मान्याः कुलपतिमहाभागाः रजनीशकुमार महाभागाः सन्ति च। ह्यः किल रात्रौ दूरवाणी आगता, भवद्भिः शास्त्रार्थसभायाः अध्यक्षपदं स्वीकर्तव्यमिति। अहं तु अल्पज्ञः, अत्र धुरन्धराः सन्ति, भाष्यकाराः, टीकाकाराः, महान्तः विद्वांसः, तेषां सम्मुखम् अहं तु बालः।
तथापि अध्यक्षपदम् अलङ्कर्तव्यमिति आज्ञा, गुरूणाम् आज्ञा परिपालनीया इति कृत्वा अध्यक्षपदं मया स्वीकृतम्। भर्तृहरिः कथयति, भर्तृहरिः सज्जनानां लक्षणम् उद्घाटयति। परगुण स कथयति, कः सज्जनः? परगुण परमाणु पर्वतीकरणं नाम सज्जनानां लक्षणम्। परगुण परमाणून् पर्वतीकृत्य सन्तः कियन्तः सन्ति? अतिविरलाः। मम अल्पज्ञानमपि सन्दृष्ट्वा अध्यक्षपदं यैः दत्तं ते सन्त एव, नो चेत् गुणग्राहिणः सहृदयाः विरला भवन्ति। तथापि रजनीश कुमार महाभागाः सन्त इति भर्तृहरि अभिप्रायेण वच्मि। अहं धन्यवादान् समर्पयामि च। अत्र चर्चाया विषये शिरोलेखः वर्तते। तत्र भारतीयदर्शने युगानुकूलं पुरुषार्थमीमांसा पुरुषार्थविचारः, चतुर्विधपुरुषार्थविचारः। अत्र भारतीयदर्शने इति एकवचनं प्रयुक्तम्, एकवचनं वर्तते। तत्र शास्त्रार्थो न भवेत्, कोलाहलो न भवेत्, वादविवादो न भवेत् इति स्पष्टमहं वदामि। भारतीयदर्शनेषु इति ग्राह्यं। द्वितीयं युगानुकूलम् इति वर्तते। युगानुकूलं नाम आधुनिकसमये साम्प्रतिके काले पुरुषार्थविचारः, चतुर्दशपुरुषार्थविचारः। कथं? तत्र अस्माकं दर्शनेषु पुरुषार्थविषये अथवा पुरुषार्थाः कथं प्रयोक्तव्याः जीवने सम्प्रति, तत्र प्रासङ्गिकता तद्विषये विचारः कर्तव्योऽस्ति। तत्र अहं शास्त्रीयसभायां सर्वदा कोलाहलोपविद्वांसः विवदन्ति, प्रवदन्ति, सम्प्रति कोलाहलमपि कुर्वन्ति। अत एव मया विद्वांसः प्रार्थ्यन्ते, कोलाहलो न कर्तव्यः, वादः भवतु विवादो मास्तु, स्वमतम् अत्र प्रकटीकर्तव्यं, प्रथमं मध्ये मध्ये प्रश्नादिकं नैव कर्तव्यं, स्वमतं प्रकटीकर्तव्यं, तत्र वादः भवेत् इति सम्प्रार्थ्य प्रास्ताविकादहं विरमामि। बहुत बहुत धन्यवाद। अब हमारे विश्वविद्यालय के डॉक्टर कृष्णचंद्र पांडे जी का स्वागत शेष रह गया था, और इस स्वागत के क्रम में मैं पुनः माननीय कुलपति जी से आग्रह करता हूं कि प्रोफेसर कृष्णचंद्र पांडे जी का भी सूतमाला और अंग वस्त्रम से स्वागत हो। महोदय, आपका बहुत बहुत स्वागतम, शुभ स्वागतम भवताम, हार्दम हार्दम स्वागतम। डॉक्टर कृष्णचंद्र पांडे जी बौद्ध दर्शन के वरिष्ठ आचार्य हैं और आप महात्मा गांधी अंतर्राष्ट्रीय विश्वविद्यालय में सहायक प्रोफेसर हैं। आप अपने विषय के मर्मज्ञ पंडित हैं और आप इस शास्त्रार्थ सभा में भाग ले रहे हैं, हिस्सा ग्रहण कर रहे हैं। महोदय, आपका बहुत बहुत स्वागत। अब इस शास्त्रार्थ सभा का विषय प्रवर्तन हो, इसके लिए कविकुल गुरु कालिदास संस्कृत विश्वविद्यालय के आदरणीय मनीषी कुलपति प्रोफेसर मधुसूदन पेन्ना जी से आग्रह करता हूं कि महोदय कृपया इस शास्त्रार्थ सभा में आप हम सभी को विषय से अवगत कराने की कृपा करें। प्रोफेसर मधुसूदन पेन्ना जी।
कस्य दर्शनस्य अभिप्रायः प्रस्तूयते भवद्भिः कस्य दर्शनस्य न केवलं विषयप्रस्तुतिः इदानीं हरि ओम सुप्रभातं शुभ मध्याह्नकालः अस्मद्गुरुभ्यो नमः। अद्य अस्य अन्ताराष्ट्रीय दर्शनसम्मेलनस्य अस्मिन् कार्यक्रमे शास्त्रार्थः प्रस्तोष्यते। इमे सर्वेपि महान्तः विद्वांसः समुपस्थिताः। पुरुषार्थः इति तु विषयः, तत्रापि पुरुषार्थानां युगानुकालित्वं वा अथवा युगानुसारं पुरुषार्थत्वं वा इति विषयः। एतद्विषये अहं मान्यैः समादिष्टोऽस्मि। विषयप्रस्तुतिः करणीया इति। अयि मान्याः, पुरुषार्थः इति भारतीयसम्प्रदायस्य बीजायमानः कश्चन विषयः, बीजभूतः। अस्माकं भारतीयसम्प्रदाये पुरुषार्थविचारः प्रधानो भवति। पुरुषः इति जीवः, वयं सर्वेपि पुरुषाः, स्त्रियः अपि पुरुषाः। तेषाम् अर्थः प्रयोजनम्, अतः पुरुषस्य अर्थो वा पुरुषैः अर्थ्यते इति वा पुरुषार्थो भवति। अस्माकं भारतीयसम्प्रदाये विभिन्नशास्त्रेषु विभिन्नदर्शनेषु च पुरुषार्थविचारः कृतः। चार्वाकमारभ्य वेदान्तिनं यावत् सर्वेपि पुरुषार्थविचारं स्थापितवन्तः। अद्य अयमेव विषयः यत् कः पुरुषार्थः युगानुकूलः इति। अत्र विषयप्रस्तुतिस्तावत् पुरुषार्थः कालानुसारं भिद्यते वा, कालानुसारं तस्य भेदो भवति वा इति एकः विषयः। सर्वोपि स्वस्वसम्प्रदायानुसारं पुरुषार्थं प्रतिपादयितुमीहेत कः पुरुषार्थो भवति, कस्य पुरुषार्थत्वं गुणवन्नास्ति इति विचारः अद्य भविष्यति इदानीम् अचिरादेव। आप सबको इस कार्यक्रम में स्वागत करते हुए आनंद हो रहा है कि एक अनोखा प्रयोग माननीय कुलपति महोदय रजनीश शुक्ला सर ने किया कि एक अंतर्राष्ट्रीय दर्शन परिषद के अंतर्गत इस प्रकार से शास्त्रार्थ का आयोजन किया है। इसके लिए मैं माननीय कुलपति सर का अभिनंदन करता हूं। और इसका विषय यह है कि भारतीय संप्रदाय में जैसे आश्रम व्यवस्था है वैसा पुरुषार्थ कल्पना भी है। और हमारे दैनंदिन कार्यक्रम में भी चतुर्विध पुरुषार्थ फल सिद्ध्यर्थम ऐसे अलग अलग जगह में संकल्प भी करते हैं। तो प्रश्न पड़ता है कि यह पुरुषार्थ क्या है, एक है या अनेक, उसमें परम पुरुषार्थ क्या है, चरम पुरुषार्थ क्या है, और इतर पुरुषार्थ को परम क्यों नहीं कह सकते हैं। और आज इस युग में कौन पुरुषार्थ सर्वोत्कृष्ट है, इन सारे विषयों का शास्त्र प्रमाण क्या है। हमारे पूर्वजों ने इसका विचार अपने अपने कालानुसार जो भी किया है उसका सारभूत यहाँ शास्त्रार्थ होने वाला है। आई एम वेरी हैप्पी दैट वी आर गोइंग टू विटनेस a wonderful shastrartha on this rare topic, that how purushartha changes or how purushartha concept changes in each age. So whatever our ancestors might have conceived, that purushartha may be different. So according to the time, the concept of purushartha, the approach towards purushartha may change. And now this shastrartha will throw some light on the various aspects of purushartha, the basic definition of purushartha, aspects of purushartha, and actually
in this present time, the 21st century, what can be more adoptable Purushartha, which can really give us some solace and which can assure the result. So all these scholars are assembled here to discuss this particular pertinent problem. So our Honorable Vice Chancellor sir was also discussing before coming to the stage that the Dharma and Purushartha, they have various facets. So whatever was propounded earlier or conceived earlier may not be that suitable today also. But it is to be deliberated upon. It needs to be analyzed. It needs to be verified. So this particular attempt is being made here in the presence of all these scholars, and there is no Purushartha. This can be the Puropaksha, because Charvaka says there is no Atma. When there is no eternal reality, there is no need to long for something. There is no need to toil for something, because all your life is restricted to this particular body, and there is no Atma. Therefore, there is no Purushartha. And if at all there is a Purushartha, that will be confined to your body only and bodily pleasures. So this can be taken as the Puropaksha, and we can discuss this, whether this can be pertinent even today, or the relation between karma and Purushartha, karma, Naishkarmya and Akarmanyata. So these very important topics of this today's subject will be discussed, and all these scholars will be discussing in Sanskrit, and the summary will be presented to you in English also. Thank you all. Namaste. अब श्री सचिन द्विवेदी जी, कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालय से इस सभा में पधारे हैं। हम आपसे आग्रह करते हैं अपने पक्ष को स्थापित करें। हरि ओम। षड्भिरङ्गैरुपेताय विविधैः अव्ययैरपि शाश्वताय नमस्कुर्मो वेदाय च भवाय च। सभायाम् उपस्थितान् सभाध्यक्ष महोदयान् तथा अधिमञ्चं विराजमानान् अन्यान् विदुषः उपमञ्चं च विराजमानान् विदुषः प्रणम्य मया वेदान्तानुसारेण पुरुषार्थः कः, तत्र पुरुषार्थादिविषये वेदान्ते कुत्र विचारः प्रस्तुतः इति पुरुषार्थाधिकरणं ब्रह्मसूत्रे पुरुषार्थाधिकरणम् एवं ब्रह्मसूत्रे पुरुषार्थाधिकरणम् इति विषयः निरूप्यते। तत्र आदौ को नाम पुरुषार्थः, पुरुषार्थस्य प्रवृत्तिः कथम् इति किञ्चिदुक्त्वा विषये प्रवेशः क्रियते। मुण्डकोपनिषदि तावत् द्वे विद्ये वेदितव्ये इति हस्मयद् ब्रह्मविदो वदन्ति परा चैव अपरा च। संस्कृतवाङ्मये भारतीयसंस्कृतौ च विद्याद्वैविध्यस्य विधानं भगवत्या श्रुत्या कृतम्। एका विद्या परा विद्या, अपरा च अपरा विद्या इति। तत्र पराविद्यायामपि पुरुषार्थो निरूप्यते, अपरायामपि पुरुषार्थो निरूप्यते। तत्र ऋग्वेदादि याः विद्याः तासां विद्यानाम् अंतर्भावः अपरायां यया विद्यया परस्य ब्रह्मणः अवगतिर्भवति सा विद्या पराविद्या इति नाम्ना व्यपदिश्यते। ब्रह्मावगतिः वेदांत शास्त्र व्यतिरेकेण अन्येन शास्त्रेण नैव भवति इति कृत्वा वेदांत शास्त्रोक्तं पुरुषार्थाधिकरणं प्रस्तोतुम् ईहे। पुरुषार्थाधिकरणं
भगवद्बादरायण प्रणीते ब्रह्मसूत्रे तृतीयाध्याये चतुर्थे पादे प्रथम अधिकरणत्वेन पठ्यते। अधिकरणं नाम विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं संगतिश्चेति पंचांगम शास्त्रे अधिकरणं स्मृतम्। अर्थात विषयः, संशयः, पूर्वपक्षः, सिद्धान्तपक्षः, संगतिः इत्येतैः विषयैः यत्र प्रमेयं निरूप्यते तत् अधिकरणमिति कथ्यते। इदं लक्षणं सर्वत्र नान्वेति। अत्र पुरुषार्थाधिकरणे एव साक्षात् भगवता बादरायणेन सिद्धान्ततः एव आरम्भः कृतः, अनन्तरञ्च आशङ्कादि निरूपणं क्रियते। तत्र प्रथमं सूत्रं भवति पुरुषार्थोदशब्दादिति बादरायणः। ब्रह्मसूत्रस्य तृतीये अध्याये तृतीये पादे अविद्यायाः कर्माङ्गत्वं निरूपितम्। इदानीम् अत्र चतुर्थे पादे निरूप्यमाणा या विद्या वर्तते सा विद्या पुरुषार्थं प्रति स्वातन्त्र्येण हेतुभूता वर्तते वा आहोस्वित कर्मणा अंगभावं प्रतिपद्यमाना पुरुषार्थं प्रति कारणी भवति इति विचार्यते। तत्र पुरुषार्थोदशब्दादिति बादरायणः इत्यनेन सूत्रेण पुरुषार्थः अतः शब्दादिति बादरायणः इति सूत्रस्य पदच्छेदः। अर्थात येयं विद्या प्रतिपाद्यमाना वेदांत विद्या औपनिषदा या विद्या वर्तते तस्याः विद्यायाः स्वातन्त्र्येण एव पुरुषार्थता वर्तते इति बादरायणः आचार्यः मन्यते। कुतः किं तत्र कारणम् इति चेत् शब्दात्। यथा तरति शोकम् आत्मवित् इति शब्दः, अत्र शब्दः इति पदस्य श्रुतिः वेदः इत्यर्थः। तत्र तरति शोकम् आत्मवित् इत्यस्य कः आशयः इति चेत् आत्मवित् शोकं तरति, अर्थात् आत्मज्ञानम् उद्दिश्य शोकतरणम् अर्थात् अज्ञान निवृत्तिः एव विधीयते। यतो हि आत्मवित् इत्यस्य आत्मानं विजानाति इति आत्मवित् आत्मज्ञानम् इत्यर्थः। तर्हि विरोधिवृत्त्या एव निवृत्ति सिद्ध्यति। संसारस्तु न विद्या विरोधी प्रतीयते, किंतु संसारः अज्ञान कारणमस्ति इति कृत्वा तत्र आत्मज्ञानेन संसार हेतुभूतम् अज्ञानं निवर्तते इति अस्याः श्रुतेराशयः। तथा च आत्मावारे द्रष्टव्य श्रोतव्यो मंतव्यो निदिध्यासितव्यः इत्यनेनापि वाक्येन आत्मदर्शनम् उद्दिश्य श्रवणादीनि साधनानि विधीयन्ते। अतः शब्दादिति हेतुना विद्यायाः साक्षात् पुरुषार्थत्वमस्ति इति बादरायणाचार्यो मन्यते। तत्र आशंका क्रियते शेषत्वात् पुरुषार्थवादो यथा अन्येष्विति जैमिनिः। अर्थात पूर्वमीमांसा प्रकरणे पूर्वपक्ष सूत्रमस्ति आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम्। अर्थात सर्वोपि वेदः यदि कर्मपरः स्यात् तर्हि यैः वाक्यैः कर्माणि न उच्यन्ते अर्थात नैव बोध्यन्ते तेषां वाक्यानाम् आनर्थक्यं स्यात् इति आशंकायाः समाधानार्थम् अग्रिमं सूत्रं पठ्यते विधिना त्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः। अर्थात यैः वाक्यैः कर्माणि न प्रतिपाद्यन्ते तेषां वाक्यानां विधिवाक्यैः सह अर्थात कर्म प्रतिपादकैः वाक्यैः सह एकशेषता संपाद्यते, ऐक्यं संपाद्यते। यथा अर्थवादादीनि उदाहरणानि तत्र प्रसिद्धानि। वायव्यं श्वेतमालभेत भूतिकामः इति विधिः वायुर्वै क्षेपिष्ठा देवता इति अर्थवादवाक्यम्। एतस्यैव अर्थवादवाक्यस्य साक्षात् कर्म प्रतिपादनाभावात्
वायव्य रूप यागेन अंगता साध्यते अर्थात वायुर्वै क्षेपिष्ठा देवता इत्याद्यर्थवादैः वायव्य नामकेन यागेन अतिशीघ्रं फलं लभ्यते इत्यादि तत्र स्तुतिः क्रियते। तथैव उपनिषदाम् अर्थात वेदांतेन या विद्या बोध्यते तस्याः विद्यायाः अपि अर्थवादे वा अथवा स्तुत्यर्थं वा कथंचित् विनियोगः कर्तव्यः इति पूर्वपक्षाशयः। कोऽभिप्रायः इति चेत् यथा ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यादि वाक्येन ज्योतिष्टोम यागं प्रति स्वर्गकामी एव अधिकारी, तर्हि स्वर्गरूपं यत् फलं वर्तते तादृशं फलम् अनेन शरीरेण साधयितुं न शक्यते इति कृत्वा शरीरव्यतिरिक्तस्य कस्यचित् फलभोगः स्यादिति कृत्वा शरीराद् व्यतिरिक्तः कश्चन आत्मा अवगन्तव्यः। शरीरस्य न चैतन्यं मृतेषु व्यभिचारतः इति अन्येपि दार्शनिकाः शरीरस्य चैतन्यं नानुमन्यन्ते। अतः शरीर व्यतिरिक्तस्य आत्मनः ज्ञानार्थम् उपनिषदाम् उपयोगोऽस्ति। तर्हि शरीर व्यतिरिक्तः कश्चिदात्मा स्वर्गादिफलम् अश्नुते, अतः शरीर व्यतिरिक्त आत्मनः प्रतिपाद्यमानत्वात् उपनिषदां कर्मांगता आयाति इति जैमिनिः आचार्यः अर्थात पूर्वमीमांसायाः प्रणेता आचार्यः एवं मतम् उपस्थापयति। तदानीम् अत्र आशंका क्रियते, तरति शोकम् आत्मवित् इत्यादीनि यानि वाक्यानि वर्तन्ते तानि वाक्यानि ज्योतिष्टोमेन स्वर्गकामो यजेत इतिवद् वाक्यान्येव सन्ति। कुतः इति चेत् तत्रापि स्वर्गमुद्दिश्य ज्योतिष्टोमादियागाः विधीयन्ते, अत्रापि आत्मज्ञानं शोकतरणमुद्दिश्य आत्मज्ञानं विधीयते। तर्हि उद्देश्य विधेय भावः समानः वर्तते, फलश्रवणमपि वर्तते इति कृत्वा फलस्य पृथक् रूपेण श्रूयमाणत्वात् एतेषां कर्मांगता नास्ति, अर्थात उपनिषदा विहिताया विद्या तस्याः विद्यायाः कर्मांगता नास्ति इति चेत् उच्यते यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इत्यादि वाक्येष्वपि यत् फलं श्रूयते तस्य फलस्यापि स्वातन्त्र्येण फलाभावाद् यथा अर्थवादत्वमेव तत्र कल्पितं प्रकल्प्य च कर्मणि समन्वयः कृतः तद्वत् इहापि द्रष्टव्यम् इति। तथापि इत्थं पूर्वपक्षे प्राप्ते उच्यते अधिकोपदेशात् तु एवं स्यात् बादरायणस्य तद्दर्शनादिति। अर्थात यद्यपि विद्यायाः कर्मांगता साधनाय अनेके हेतवः प्रदर्शिताः, सामान्यतया अस्मिन् अधिकरणे भगवता बादरायणेन 16 सूत्राणि प्रणीतानि, तत्र 6 सूत्रैः पूर्वपक्षः उपस्थाप्यते, अवशिष्टैः सूत्रैश्च सिद्धान्तः उपस्थाप्यते। अत्र संक्षेपेण मया पूर्वपक्षः कः सिद्धान्तः कः इति उच्यते। तत्र अधिकोपदेशात् इति हेतुना उपनिषद विहिता या विद्या वर्तते तया विद्यया तस्याः विद्यायाः स्वातन्त्र्येण पुरुषार्थता वर्तते। को नाम अधिकोपदेशः इति चेत् वायव्यं श्वेतमालभेत भूतिकामः इतिवत् यदि सकृदेव उपदेशः स्यात् तदानीं कदाचित् कर्मांगता कल्पयितुं शक्येत, किन्तु प्रत्युपनिषदम् अनेकानि वाक्यानि यैश्च वाक्यैः स्वातन्त्र्येण साधनत्वं नाम ब्रह्मज्ञानं प्रति साधनानि विधीयन्ते, तत्फलं च विधीयते इति कृत्वा अयम् अधिकोपदेशः। तत्र सयो हवै ब्रह्मवेद ब्रह्म भवति इत्यनेन अपि वाक्येन ब्रह्मविदः ब्रह्मभावः विधीयते। तरति शोकम् आत्मवित् इत्यादि वाक्यैः अपि शोकतरणं भवति इति फलं निरूप्यते, आत्मज्ञानं विधीयते।
ब्रह्मविदाप्नोति परम इत्यत्रापि ब्रह्मविदः परभावः निरूप्यते। आम् पुरुषार्थः आधुनिकसमये सम्बन्धः एवमेवम् अस्तु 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 जानामि नाम परन्तु क्षन्तव्योऽयं सङ्गृह्य उच्यताम्। आमाम् अस्तु एतद् अधिकरणस्य आधुनिकदृष्ट्या यदि विवेकः क्रियते तर्हि द्वयोः दर्शनयोः समन्वयः उपस्थापने विनियोगः कर्तुं शक्यते। यतोहि कर्म एव पुरुषार्थ कर्मणा प्राप्यमानायाः मोक्षः स्वर्गादिरूपः मोक्षः सः एव पुरुषार्थः इति मीमांसकाः आत्मज्ञानेन उच्यमानः मोक्षः इति वेदान्तिनः। तत्र यदि भगवत्पादानां मतं यदि अवलोक्यते तर्हि तत्र द्विविधा धर्मः व्याख्यातः प्रवृत्तिलक्षणः निवृत्तिलक्षणश्च। तत्र योऽयं प्रवृत्तिलक्षणः मार्गः व्याख्यातः सोऽपि आरात् मोक्षं प्रति मोक्षरूपपुरुषार्थं प्रति उपकारी भवति इति कर्मणामपि आरात् मोक्षरूपपुरुषार्थं प्रति कारणत्वं वर्तते इति अधिकरणस्य आधुनिकता वक्तुं शक्यते इति निरूप्य विरमामि। धन्यवादाः। साधु साधु घर साउंड जा रहा है किधर जा रहा ब्रह्मसूत्रम अधिकृत्य पुरुषार्थस्य स्वरूपम तद आवश्यकता साधुरीत्या प्रतिपादितम्। एतदनन्तरं प्रतिपादित सिद्धान्तानां विषयाणां सारसंक्षेप रूपेण प्रस्तुतिपूर्वकम् अनुवादपूर्वकं स्वसिद्धान्तस्य स्वपक्षस्य स्थापना क्रियते। आचार्य सदा सच्चिदानंद मिश्र महाभागाः सदस्य सचिवाः भारतीय दार्शनिक अनुसंधान परिषद अनुरुध्यते मया। नमो नमः। तत्र भवद्भिः वेदांत दिशा अद्वैत वेदांत दिशा पुरुषार्थस्य किं स्वरूपमस्ति इति प्रतिपादितम्। तत्र मुण्डकोपनिषदि तावत् श्रूयते द्वे विद्ये वेदितव्ये परा च अपरा चेति। In Mundakopanishad it is said that there are two kinds of vidyas. One is Paravidya and another is Aparavidya. So there is Paravidya, and through Paravidya one gets liberation, gets liberated. संसार भूतम अज्ञान संसार भूतस्य अज्ञानस्य निवृत्तिः. So from Paravidya, that is the highest knowledge, from highest knowledge this ignorance is removed, and this ignorance itself is the cause of this sansara, this world. Therefore the Param Purushartha, the highest Purushartha, is actually moksha, and that is said in the sutra, in the Vedanta Vakyas, in Vedanta sentences, that Brahmavid Brahmaiva Bhavati, Brahmavid Apnoti Param. Who knows Brahman becomes a Brahman. Who knows Brahman achieves the highest. Brahmavid apnoti param. So in that way, and here you have established your position, the position of Advaita Vedanta, refuting the position of Mimamsa philosophy.
Because according to Mimamsakas, all the Vedic sentences should be understood as a type of injunction, vidhi. And that is the sutra, vidhinat pekavakyatvat amnayasya kriyarthatvad anarthakyam atadarthana. Because the amnaya is actually, the Vedas are actually they are conveying something to, they are prescribing something to perform. Therefore, where we do not find any kind of prescription, those should be somehow understood in relation with that prescription. And that is the essence, and the Acharya Shankara refuted this Vedantic position, this Mimamsa position, and established that this statement, this understanding is not correct one. That all the Vedas should be understood in relation with injunction alone. Because there are other types of statements which cannot be understood in the same way here, and that was your position. So, in that way, you have presented Vedanta philosophy and its Purusharth. Bhavata evamatra pratipaditam yat Vedanta disha, Advaita Vedanta disha, Purushartha kah bhavati, Parama Purushartha bhavati, Moksha Brahma Jnanameva Purushartha, Yatohi Brahmavid apnoti param anaya ritya punascha brahma vapti विस्मृतस्य कंठाभरणस्य चामीकरस्य प्राप्तिरेव. तर्हि अनया दिशा पुरुषार्थस्य या स्थितिः भवति, 20 शताब्द्यां सा स्थितिः अनेकैः विचारकैः आलोचिता. तत्र एवं in 20th century there were many scholars who rejected this claim that there are 4 kinds of purusharthas. And in your presentation, you established that there is only one purushartha, that is moksha. And that is somehow true, because moksha is param purushartha. Therefore, this statement is true. However, Shankara doesn't deny other purusharthas, because dve veditavye paracha aparacha. Through aparavidya, we achieve all these 3 purusharthas. And through Paravidya, we only achieve this Parama Purushartha. So that was the contention. And according to Acharya Shankara, there are 2 levels of Purusharthas. One level of Purushartha in which there are 3 Purusharthas, Dharma, Artha and Kama. And there is 4th level of Purushartha, that is Moksha Purushartha. In that way, both things can be understood. However, I am little bit confused, because it is told to me to present my views, and I am yet to formulate my views. Just now I got my one book presented here, and in this book I have argued that there is only one kind of purushartha, that is Kama Purushartha, and there are no other purusharthas. And the reason is that there is no moksha. Moksha is not possible at all, because it is actually based on an assumption that there is one knower, one Atman, who is different from body, and who is not somehow anyhow experienced. The Atman goes always beyond our experience. So it is said in Shruti also that ashariram vavasantam na priya priye spishataha. So the meaning of this statement is that if one is devoid of body, there is nothing like priya, nothing like apriya. So nothing can be said that it is priya, lovable, loved one, and nothing which is hated. Therefore, any kind of experience must happen in the body itself. Therefore, any kind of philosophical inquiry must be based on this assumption.
Otherwise, so in this book, I have pondered over this issue, and I have concluded that there are actually two purusharthas, and one purusharth is gauna purushartha, and another one is mukhya purushartha. Arth, artha kamo purushartho. There are two purusharthas, artha and kama. Arth is actually gauna purushartha because arth is sadhana, arth is an instrument in fulfilling kama. So this assumption that when you are saying that there is only one purushartha, mena purushartha, kama purushartha, and this is a proper understanding, common understanding in this present context, because we are thinking in this present context. And in this present context, this is a most dominant philosophy at all. Because we are living in 21st century, and this 21st century, it is established all the ideas in Western philosophical tradition could be understood in this way, that, and also the development of science could be understood in the same way, that this person is actually a product of matter. And this is the philosophy propounded by Charvaka. So I don't say that Charvak philosophy is a kind of Purva Paksha. Rather, my position is in this book that Charvak is actually a Siddhanta Paksha. As I concluded in this book, let me read the last shloka of this. In Nyaya Manjari, Jayanta Bhatta has given that nahi lokayate kinchit kartavyam upadishyate vaitandik kathaivasau na punaha kaschidagamaha. And to refute this, I have coined another way to respond this objection. Katha vaitandiki neyam tarka marganusarini lokayatra prasarartham ajima lokapaddhatihi. So this is actually the way people should behave. Lokayat marga. And if in so far they are not grasped by the wrong arguments, kutarka. Because according to Charvaka, all the arguments presented by Nayayikas, Vaisheshikas, Sankhyas, and also Vedantins are actually kutarka. Why is it so? Because their argument, their position is this one, that there should be a limit to the tarkas. And what should be limit of tarka? The limit of tarka should be what is perceptible, what is experienced. That is the limit of every kind of argumentation. And if any argumentation goes beyond that limit, that tarka ceases to be sattarka. Therefore, all these are actually not sattarka, rather these are kutarka. So in that way, if we accept, and it is very well established in this way, that whatever we are experiencing, and every experience, every argument, every experience can be explained following the Charvak way of philosophizing. So if in that way everything can be explained, here there could arise one question, that people act not only help for the sake of their well-being, but also act for the well-being of others. So you cannot refute that no action is there which is for the sake of others. So I have concluded that sarvohi pararthopi vastuta swartha evahi. Actually, every parartha, when one is acting for the sake of others, it is actually they are acting for the sake of themselves. Because there is a need of order, social order. And if there is no social order, nobody can achieve their purushartha. Suppose everybody is looting. In that situation, no one will be happy. So in order to be happy, everybody needs to act, everybody has to follow some rules. And here I have given one example. We all enjoy play, krida, okay? And any play must follow some rules. And if rules are not followed by the participants,
they cannot enjoy the play. Therefore, in this world also, in order to live and in order to enjoy, and this word is itself, this is the limitation. So, in this world, we have to enjoy, and in order to enjoy, that enjoyment is actually known as kama. This kama should not be understood, should be limited to the physical intimacy, copulation. But this is limited, this is beyond this also. Wherever one is enjoying, because suppose one is playing very beautiful veena, one is listening to very beautiful Sangeeta. So all these are actually, and many people enjoy reading novels. So don't you say that this is a kind of purushartha? Because if they are not playing, if they are not reading, they don't enjoy. And in order to enjoy this life, wherever we are enjoying, every enjoyment is actually a kind of purushartha. So it is included in kama. And there is a support from the Kama Sutra of Vatsyayana. He said, Kama Mulatvat Sarvasam Kalanam. So all the arts are based on kama. Therefore, this is my conclusion, and this is conclusion following the footstep of Charvaka way of thinking, that there is only one Purushartha, and that Purushartha is kama. And if there is any kind of other Purushartha, Artha, and anything else, that is reducible to kama or Artha, if that is a Purushartha. And moksha is not at all any kind of Purushartha, because it is no way experienced, and there is no arguments to prove it. Therefore, this is the Charvak way of thinking on this issue. And I think when we are thinking about Yuganukula Purushartha Mimamsa, this position must be taken into care. Thank you very much. आधुनिक बृहस्पति जी आधुनिक modern बृहस्पति founder of Charvaka system, very nicely explained. Thank you very much. Thank you, sir. प्रोफेसर गणेश ईश्वर भट्ट महोदयः तावत् ते वेदान्तदर्शने निष्णाताः, कृपया प्रतिपादयन्तु। सदाशिवसमारंभ शंकराचार्य मध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अस्याः सभायाः अध्यक्षान् एवं अत्र मञ्चे उपविष्टान् सर्वान् विदुषः प्रणम्य मदीयं विषयम् आरभे। सच्चिदानन्दमिश्रमहाभागैः सम्यक् विषयः उपस्थापितः। वस्तुतः दार्शनिकः सः यः कोऽपि वा भवतु, व्यवहारकाले चार्वाक एव भवति। गोष्ठ्यां सर्वे वेदान्तिनः, व्यवहारकाले तु चार्वाकः। तत्र सर्वदर्शनसङ्ग्रहः एवं अन्ये च केचन दर्शनग्रन्थाः भवन्ति, यस्मिन् ग्रन्थे बहूनां दर्शनानां सङ्ग्रहः कृतः। तत्र आदौ भवति चार्वाकदर्शनं, तदपि एकं दर्शनं वर्तते। कुतः? स्वशरीरमपि उपेक्ष्य अन्यत्र भ्रमतां जनानाम् अन्ततो गत्वा स्वशरीरं वा पश्यन्तु, बाह्यानि वस्तूनि भवन्तः पश्यन्तः तत्र विचारयन्तः, तत्र किं कर्तव्यम् इति महान् विचारः क्रियते। स्वशरीरं पश्यन्तु इति आदौ विषयेषु रममाणान् जनान् चार्वाकः किञ्चित् अन्तः आनयति। अतः तदपि आदौ अवश्यं पठनीयं, पाठनीयं। तत्रत्य विषयाः झटिति जनान् आकर्षन्ति। चार्वाकः यद्वदति बहु सम्यक् वदति। यावज्जीवं सुखं जीवेत् तृणं कृत्वा घृतं पिबेत्, भस्मीभूतस्य देहस्य पुनरागमनं कुतः, सुखम् इदानीं जीवनकाले एव अनुभवितव्यं, यदि मरणं प्राप्नुमः ततः परं सुखम् अनुभवितुं न शक्यते। तत्र दुःखमपि अस्ति खलु इति चेत् सत्यं दुःखमस्ति, कथञ्चित् दुःखं परिहृत्य सुखमेव प्राप्तव्यम् इति चार्वाकदर्शने उच्यते।
इदम् एकं दर्शनं तत्र चार्वाकदर्शननिरूपणावसरे इति उक्तं स पुरुषार्थो नाम कः भवति वस्तुतः पुरुषः लोके किम् इच्छति पुरुषेण अर्थ्यमानं किम् इति चेत् सुखं दुःखनिवृत्तिः सुखप्राप्तिः दुःखनिवृत्तिः एतदुभयमेव पुरुषार्थः भवति अनयोरेव कश्चन प्रपञ्चः धर्मः अर्थः कामः मोक्षः इति तत्र काममोक्षयोः स्वतः पुरुषार्थत्वमुच्यते एवं धर्म अर्थयोः सुखसाधनत्वात् पुरुषार्थत्वमुच्यते एवं स्थितौ दर्शनग्रन्थेषु वयं पश्यामः चार्वाकदर्शन व्यतिरिक्तेषु दर्शनेषु पश्यामः अर्थकामयोः कथञ्चित् लोकतः ज्ञानं भवति अतः अर्थो वा कामो वा दर्शनग्रन्थेषु बहुधा निरूपणीयो नास्ति इति अस्माकं दार्शनिकाः मन्यन्ते यथा इदानीं कामः इत्युक्तं कामः कस्यचित् पुरुषस्य कृते पुनः शास्त्रात् न शिक्षितव्यो विषयः कुतः सर्वेपि प्राणिनः कामप्रवृत्तिषु स्वयमेव प्रवर्तन्ते तत्र कश्चन श्लोकः उद्धृतः वर्तते वात्सायनसूत्रव्याख्यायां क्वचित् विनोपदेशं सिद्धो हि कामो नाख्यातशिक्षितः स्वकान्तारमणोपाये को गुरुर्मृगपक्षिणाम् इति सः पृच्छति एवञ्च सहजतः प्रवृत्तिर्भवति तर्हि शास्त्रं किं करोति इत्युक्तौ तस्य धर्मत्वं स्थापयति सः कामः यः स्वाभाविकः सर्वेषु प्राणिषु दृश्यमानः सः धर्म विरुद्धो न भवेत् इति शास्त्रस्य अभिप्रायः अत एव गीतायाम् इदं प्रसिद्धं वचनं वर्तते धर्माविरुद्धो भूतेषु कामोऽस्मि पुरुषऋषभ कामस्य त्यागः सर्वैः कर्तव्यः इति दर्शने विशिष्य मया अद्वैतदर्शनमाश्रित्य उच्यते तथा नोच्यते धर्म अविरुद्धकामः तत्र अवश्यं सम्मतः उपनिषत्स्वेव वयं पश्यामः तत्र किमुच्यते अध्ययनानन्तरं केनचित् पुरुषेण किं कर्तव्यम् इत्युक्तौ एवं खलु उच्यते आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मां व्यवच्छेत्सीः अध्ययनानन्तरं भवता शास्त्रीयेन मार्गेण विवाहं कृत्वा प्रजातन्तोः रक्षणं यथा स्यात् विच्छेदनं यथा न स्यात् तथा कर्तव्यम् इति उपनिषदः उपदिशन्ति पुनश्च तत्रैव गत्वा अग्रेपि प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च इति उपनिषत्सु उच्यते प्रजा उत्पाद्य प्रजनः इत्युक्तौ ऋतौ भार्यागमनं प्रजातिश्च स्वाध्याय प्रवचने च प्रजातिः इत्युक्तौ अस्य पुरुषस्य इतोपि कर्तव्यं वर्तते पुत्रः उत्पन्नः उत्पादितः प्रजातिश्च प्रजातिः नाम पौत्रस्य उत्पत्तिः कथं स्यात् इत्युक्तौ पुत्रस्य विवाहः कर्तव्यः पित्रा एवं परम्परा उपनिषत्स्वेव अनुसृता वर्तते अतः तत्र कामविषयेपि निरूपणम् अर्थविषयेपि निरूपणम् अस्त्येव तत्रैव तैत्तरीयोपनिषदि वयं पश्यामः प्रथमतः यश्छन्दसां वृषभो विश्वरूपः इत्यारभ्य मेधाकामस्य मन्त्राः पठिताः मेधा प्राप्त्यर्थं धीर्धारणावती मेधायाः प्राप्त्यर्थं के मन्त्राः अपेक्षिताः इत्युक्त्वा मेधा प्राप्तेः परं श्रीः प्रार्थ्यते तत्र आवहन्ति वितन्वाना कुर्वाणा चिरमात्मनः इत्यादयः मन्त्राः श्रीकामम् उद्दिश्य यः श्रीः धनम् इच्छति तस्मै मन्त्राः उपदिष्टाः किमर्थम् उपनिषत्सु धनप्राप्त्यर्थम् उपायः उच्यते मन्त्रः उच्यते इति चेत् भाष्यकाराः वदन्ति श्रीकामः अस्मिन् विद्याप्रकरणे उपदिश्यमानः धनार्थः धनञ्च कर्मार्थं धनं लब्ध्वा किं कुर्यात् कर्म कुर्यात् यागादिकं कर्म कुर्यात् कर्म च चित्तशुद्ध्यर्थम् उपात्त दुरुतिक्षय वारणार्थं तत्क्षये हि विद्या प्रकाशते एवञ्च धनं प्राप्य यागादि कर्मानुष्ठानं येन अस्य चित्तस्य पुरुषस्य चित्तं शुद्धं भवति ततः परम् एव विद्या प्रकाशते अत एव तत्र इदं वचनमुदाहृतं ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणा वयं गीतायाम् अन्यत्र च पश्यामः स्पष्टं मार्गद्वयम् उपदिष्टम्
अस्माकं शास्त्रे कुत्रापि सर्वे जनाः सन्यासिनो भवन्तु इति नोक्तम्। अत एव गीतायां पश्यामः अर्जुनः यदा स्वकर्तव्यं युद्धं परित्यज्य अहं श्रेयो भोक्तुं भैक्षमपीह लोके इति वदति। अहं भिक्षाटनं कृत्वा जीवामि, युद्धं न करोमि इति यदा वदति तदा भगवान् तं स्मारयति, भवान् क्षत्रियः, क्षत्रियो भूत्वा भवता स्वधर्मः अनुष्ठेयः, स्वधर्मे निधनं श्रेयः, श्रेयान् स्वधर्मो विगुणात् परधर्मात् सुनिष्ठितात्। परधर्मः यो वा भवतु स परधर्मः खलु। परदाराः याः वा भवन्तु ताः परदाराः भवन्ति। अतः भवता क्षत्रियेण सता स्वधर्मः अनुष्ठेयः। एवञ्च तत्र अयं योगमार्गः इति नाम्ना निर्दिष्टः वर्तते। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। अस्माकं दर्शनग्रन्थेषु ज्ञानम् उपदिष्टं, कर्मापि उपदिष्टम्। दर्शनेषु विशिष्य पुरुषार्थः इति यदा उच्यते मोक्षः परमः पुरुषार्थः भवति, तम् उद्दिश्य महान् विचारः क्रियते। यदि मोक्षमुद्दिश्य विचारः न क्रियते तद् दर्शनमेव नास्ति, इति स्थितिः। चार्वाकदर्शनेपि मोक्षः उपदिष्टः। किं कर्तव्यं? मरणं। मरणं भवति चेत् मोक्षः, तदुपरि किमपि नास्ति। अद्वैतदर्शने पुनः एक एव उपायः वर्तते मोक्षमुद्दिश्य, यः साक्षात् साधनमित्युच्यते ज्ञानादेव तु कैवल्यम्। अद्वैतदर्शने तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अयनाय। अयनाय मोक्षाय आत्मज्ञानं विहाय अन्यः उपायः नास्ति। तं विदित्वा एव अतिमृत्युमेति, तमेव विदित्वा। तत्र पराविद्या अपराविद्या इत्युक्तम्। अपराविद्यया यया कयाचित् विधया विषयः ज्ञायतां, किन्तु अनात्मज्ञानेन अनात्मवेदनेन मोक्षः न प्राप्यते, तमेव विदित्वा आत्मज्ञानेन इति स्पष्टं श्रुतिः उपदिशति। अतः अद्वैतदर्शने इतराणि सर्वाणि साधनानि परम्परया साधनानि भवन्ति पुरुषार्थं प्रति। तत्र गीतायां यथा उच्यते ध्यानं, योगः, अनन्तरं कर्म, भक्तिः, तैः सह ज्ञानमपि। किन्तु सर्वेषाम् इतरेषां साधनानां सत्त्वेपि मुख्यं साधनं तु पुरुषार्थस्य ज्ञानम्। अत एव स्पष्टं निर्णयरूपेण वदति भगवान्, सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। ध्यानं, योगः, भक्तिः सर्वाणि साधनानि अवश्यम् उपादेयानि, किन्तु सर्वेषामपि साधनानां पर्यवसानं कुत्र इति चेत् ज्ञाने। अतः ज्ञानम् एकमेव पुरुषार्थस्य अर्थात् परमपुरुषार्थस्य साधनं। परमपुरुषार्थ इति कुत उच्यते इत्युक्तौ इतरे अर्थाः क्षीयन्ते, यतः तद् यत्नतः सम्पादितं वर्तते, अत एव क्षीयते। मोक्षस्तु स्वस्वरूपत्वात् न उत्पद्यते न वा नश्यति, अतः अयं नित्यः, अतः परमपुरुषार्थः स च आत्मज्ञानेन लभ्यते इति कृत्वा अस्मिन्नपि काले आत्मज्ञानम् अस्माभिः प्राप्यते न वा, मोक्षः प्राप्यते न वा, तत्सर्वं भवतु नाम। तथा सुलभतया ज्ञानप्राप्तिः मोक्षप्राप्तिर्वा न भवति। स्वयं भगवान् वदति, बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। अनेक जन्म संसिद्धः ततो याति पराङ्गतिम्, किन्तु मार्गस्थो नावसीदति इति वर्तते। अध्यात्मग्रन्थेषु वयं पश्यामः साधनानि बहूनि उपदिश्यन्ते। यथा गीतायाम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च। साधनानि तानि वर्तन्ते, तेषां साधनानाम् अनुष्ठानेन ज्ञानम् इदानीम् अस्मिन् जन्मनि प्राप्यते न वा, किन्तु पुरुषं सात्विकं करोति, दैवी सम्पत्तेन प्राप्यते। एवञ्च दैवी सम्पत् विमोक्षाय कालान्तरे मोक्षः प्राप्येत। अस्मिन् लोके सः कश्चन साधुपुरुषः भवति। ततः लोके अद्यापि अपेक्षितं किम् इत्युक्तौ साधूनां सज्जनाः, समाजदृष्ट्या सज्जनाः अपेक्षिताः, स्वस्य दृष्ट्या मनश्शान्तिः अपेक्षिता। मनश्शान्तिः कथं लभ्यते इत्युक्तौ मनः सात्विकं भवति चेत् मनश्शान्तिः। मनसः सात्विकत्वसम्पादनायैव बहूनि प्रागुक्तानि साधनानि भवन्ति। अतः अस्मिन्नपि काले वयं सर्वे दार्शनिकमार्गे गत्वा मनश्शान्तिं प्राप्नुमः। ज्ञानं यदि भाग्यं वर्तते ज्ञानम् अस्मिन् जन्मनि, नो चेत् जन्मान्तरं तु अस्त्यैव, जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। अतः तस्यां दिशि गच्छामः, मार्गस्थो नावसीदति इत्युक्त्वा सर्वेभ्यः धन्यवादान् अभिनन्दनानि च उक्त्वा विरमामि।
भवन्तु भवन्तः समतं प्रस्थापयन्तु एवं I wish to put forth my views in English itself in order to, for the facility of the keeping the audience in mind. people can understand. Yeah. So I'm a student of Nyaya Shastra and Vedanta, but I wish to put forth my views upon Purushartha according to the school of Nyaya. So there are essentially 4 Purusharthas which are called as Dharma, Artha, Kama and Moksha. Even according to the school of Nyaya, these 4 Purusharthas have a place in all the 16 Padarthas which are propounded by Gautama Dharma Sutra as Pramana, Prameya, Samshaya, Prayojana, Drishtanta, Siddhanta, Vayava, Ityadi Sutra. In this Nyaya Sutra, whatever the 16 Padarthas or the whole cosmos has been classified into 16 Padarthas, and amongst them, these 4 Purusharthas also have their own place. And the views that have been put forth by my previous Acharya according to the Vedanta Shastra do not actually, they are in term with Nyaya Shastra, I could say that much. So, Artha and Kama being the natural Purusharthas, or they are very much evident in the society is one thing. And Dharma has a place in order to regulate these both Purusharthas, that is Artha and Kama, so that they do not go, they help in maintaining the equilibrium of the cosmos. So the Dharma element is very much needed in order to achieve the Parama Purushartha, which is called as Moksha. So what is Moksha? Atyantiki dukkha nivrittihi apavargaha. So the last dukkha nivritti. So essentially there are 2 Purusharthas, or there are 2 things that each and everyone actually wishes for. One is the desire for happiness and the avoidance of sorrow. So this is how the natural state of any human being is, that we crave for happiness and we wish to avoid the antonym of happiness, that is the opposite of happiness, which is sorrow. So where does this Nyaya Shastra has a place in it? One is in understanding the nature of Purusharthas, the understanding the nature of what is Sukha and Dukkha, and what are the means of Sukha and Dukkha. So in defining them, in examining them. So Trividha chasya Shastra Pravrittihi Uddeshaha Lakshanam Pariksha. This is what the Nyaya Shastra says. That is, the Nyaya Shastra's emphasis is upon understanding or defining or understanding the nature of Sukha and Dukkha and their sadhanas, or the means of this Sukha and Dukkha, through the definitions of Sukha and Dukkha and the means of Sukha and Dukkha, and examining them, the nature of what is Sukha, whether it is eternal or not, and what are the means of achieving them. So Purusha is here in the context of Purushartha. So what is a Purushartha? Yad jnatam sat svavirtitaya ishyate sa Purushartha. So after knowing something, one which is being desired is called as Purushartha. So what is that? After knowing or after experiencing, what we desire is for happiness, and what we wish is that we don't want to experience an emotion which is exact opposite to happiness, that is sorrow. So we want to avoid sorrowness and we want to achieve happiness. So this is the and we wish for an eternal happiness or an eternal state of avoidance of dukkha or sorrow.
an eternal state where you don't experience sorrow, which is essentially expressed as happiness. Dukkha bhave sukhi samvrtoham, or else. So there are two ways in putting it. So at the end, it is moksha is can be encapsulated in as a state wherein you do not experience an iota of sorrowness, is itself is one purushartha according to the school of Nyaya. I could say that much. Whether an eternal happiness, a state of eternal happiness exists or not is a different issue. So that is why it has been defined that atyantiki dukkha nivrittihi. A state in which you do not experience sorrowness is called as moksha according to the school of Nyaya. And each and everyone thrives for that position, and happiness is whatever we experience, the happiness in the current state is called as satishaya sukha. That is, it is not a state of happiness which is eternal, because we cannot achieve or we cannot experience happiness for a longer period of time. It has a validity. It is very short. You can only experience happiness for a limited period of time, and hence logically the experience of happiness cannot be eternal, but there could be a state wherein which you do not experience sorrow. So this is what is the viewpoint of Nayayikas. And in order to achieve this state, dharma, artha and kama are a path in which, so in a journey of experiencing the state of moksha, dharma, artha and kama are very much essential, and dharma is the regulating entity which helps to maintain the equilibrium of the cosmos, is what I wish to put forth according to the eyes. Samprati Mahan Vilambo Yataha Samprati Bhojanasya Samya. It is the lunch time. Therefore, we are concluding this session here. It will be continued after 3 o'clock. If you are interested and come to join, the separate parallel session will be going, will be handled. Therefore, after 3 only we are meeting together. Puna Trivadana Nantana Matreva Melanam Bhavishyati Shastartha Sabha Prachalishyati. Namo Nama Bhojanartham Gantavyam Savatvi Sarvairapi. कुछ सूचनाएं हैं, कृपया ध्यान दीजिएगा। जो भी प्रतिभागी, आज आप लोग को मेल आ गया होगा, आज और कल सांस्कृतिक कार्यक्रम है, तो जो भी प्रतिभागी उस सांस्कृतिक कार्यक्रम में भाग लेना चाहते हैं वो उत्कर्ष उपेंद्र सहस्त्रबुद्धे से संपर्क कर सकते हैं। You all must gone the mail that today and tomorrow there will be a cultural program. Whoever the delegates who are interested to participate in those cultural program could contact Utkarsh Upendra Sahasrabuddhe. I'm just announcing the number. You guys can note down the number.